नमस्ते स्तु महामायी श्रीपिठे सुरपूजिते शङ्खचक्रगताहस्ते मालक्ष्मी नमस्तुते, नमस्ते कौलारुटे कोलाहसुरभयं कुमारी कुमारे वैष्णवी नौमि मा लक्ष्मी सर्वज्ञ सर्वभरते सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी मा लक्ष्मी सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्तिसदा देवी मा लक्ष्मी अद्यन्तरहिते देवी आद्यशक्तिमहेश्वरी योगिजययोगसुमन्ते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारोद्रे महाशक्तिमहोदरे मा पापरे दे, देवी महालक्ष्मी नमोस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परवेशि जगन्माथ महालक्ष्मी नमोस्तु श्वेतां मगते दे धरे देवी नाणालङ्कारपोषिते जगत्तिते जगन्मातः मालक्ष्मी नमस्तु ते नमस्ते सुमहामायि श्रीपिठे सुपूजिते शङ्खचक्रगताहस्ते महालक्ष्मी नमस्तुते नमस्ते करुणारुटे नमस्ते। नमस्ते कोलासुरभयं करे लक्ष्मी नमास्तु ते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिः प्रदायिनी मन्त्रमूर्तिसदा देवी मालक्ष्मी नमास्तुते अद्यन्तरहिते देवी अद्यशक्तिमहेश्वरी योगिजययोगसुमन्ते मालक्ष्मी नमास्तुते स्थूलसूक्ष्महारन्त्रे महाशक्ति महोदरे देवी महालक्ष्मी रे पद्मासन महालक्ष्मी देवी पदमासन स्थिती पर ब्रह्मस्वरूपिनी परेश महालक्ष्मी नमोस्त श्वेता ूजिते शङ्खचक्रगताहस्ते महालक्ष्मी नमस्तु नमस्ते, नमस्ते गुरु कोलासुरभयंकरी हालक्ष्मी नमास्तुते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्तिसदा देवी महालक्ष्मी नमास्तुते अद्यन्तरहिते देवी अद्यशक्तिमहेश्वरी योगिजययोगसुमन्ते महालक्ष्मी नमास्तुते स्थूलसूक्ष्ममहारन्त्रे महाशक्तिमहोदरे पाप हरे देवि महालक्ष्मी नमस्तु ते पद्मासनस्थिते देवि परब्रह्मस्वरूपिनी परमेशे महालक्ष्मी नमस्तु ते श्वेताम्बरदे धरे देवि नानालङ्कारोषिते जगस्थिते जगन्मात महालक्ष्मी नमस्तु ते महालक्ष्मी नमस्तु नमस्ते स्तु महामायि श्रीपिठे सुपूजिते शङ्खचक्रगताहस्ते मालक्ष्मी नमस्तु ते नमस्ते करुणारुटे कोलाहसुरभयं करि कुमारी वैष्णवी नौमि मालक्ष्मी नमस्तु ते सर्वज्ञ सर्वभरदे सर्वदुष्टभयं करि देवी लक्ष्मी नमास्तु ते सिद्धिबुद्धिप्रदे देवी मुक्ति प्रदायिनी भुक्तिमुक्तिप्रदायिनी सदा देवी महालक्ष्मी नमास्तुते अद्यन्तरहिते देवी अद्यशक्तिमहेश्वरी योगि च योगसुमन्ते महालक्ष्मी नमास्तुते स्थूलसूक्ष्ममहारन्त्रे महाशक्तिमहोदरे महापाप देवि महालक्ष्मी नमस्तु ते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशे जगन्मार्थ महालक्ष्मी नमस्तु ते श्वेताम्बरदे धरे देवि नाणालङ्कार रोषिते जगत्तिते महालक्ष्मी नमस्ते नमस्ते स्तु महामायि श्रीपिठे सुरपूजिते शङ्खचक्रगताहस्ते महालक्ष्मी नमस्तु नमस्ते गौलारुटे कोलाहसुरभयं करिः कुमारी वैष्णवी नौमि लक्ष्मी नमास्तु ते सर्वज्ञ सर्वभते सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमास्तु ते सिद्धिबुद्धिप्रदेवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्तिसदा देवी महालक्ष्मी नमस्तुते ते अद्यन्तरहिते देवी अद्यशक्ति अद्यशक्तिमहेश्वरी योगिजययोगसुबन्ते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्महारोद्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मी नमोस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिनी परमेशे जगन्मात् महालक्ष्मी नमोस्तु श्वेताम्बरते दे धरे देवी नानाल मुखारोषिते जोस्थि तेज वर्णार्थ महालक्ष्मी